एतम अर्थम पौराणिकी भणितिरप्यभि अभि अभिव्यनक्ति विग्रहं देवदेवस्य जगदेतच्चराचरम् एतमर्थं न जानन्ति पशवः पाशगौरवात्। यदो ये पाशबद्धाः अपरप्रमातारः शून्यप्रमातारः बद्धाः पशवः भगवतः परमेश्वरस्य सर्वव्यापकत्वं न जानन्ति। ते केवलं स्वदृष्टिपरिमितम् एव तेषां बोधगम्यः भवति। अत एव तत्सर्वं यत्तु शास्त्रमुखेन आप्तमुखेन वा परमेश्वरस्य प्रपञ्चात्मकत्वं शास्त्रमुखेन गुरोः अनुग्रहेण वा पराहन्तया प्रपञ्चात्मैक्यम् उह्यते। जी सर्वं ममैवं विभवा इत्येवं परिजाने। ईश्वरदशायाम् आपन्नः सर्वं निरङ्कारास्पदं सर्वम् अहमेव। जी यथा तत्र शुद्धविद्यायाम् अन्तर्मुखः बहिर्मुखतया मायाधस्तनीयेषु प्रसरः भवति। अन्तर्मुखतया ईश्वर सदाशिव शक्ति और शिव इति इत्यत्र अन्तः परिस्पन्दः भवति। तो ईश्वरदशायाम् अतिरेकः भवति। चैत्यम् अतिशेरते, चितिः चैत्यम् अतिशेरते। अत एव अहमेवेदं सर्वम् इति आकारकः प्रत्ययः भवति ईश्वरदशायाम्। जी तो तत्सर्वं पशूनां बोधगम्यः न भवति। जी विद्येति चेतनां प्राहुस्तथा विद्यामचेतनां विद्या विद्यात्मकं सर्वं विश्वं विश्वगुरोर्विभोः। अविद्या इति पदं शोभनं, पदच्छेदः शोभनं। विद्या वा विद्येति चेतनम् आहुरविद्या इति जी जी पदच्छेदः। अविद्या एव अस्ति स्वामिनः। अविद्या। जी जी अविद्यामचेतनां हाँ। विद्या विद्यात्मकं सर्वं विश्वं विश्वगुरोर्विभोः। रूपमस्य न संदेहो विश्वं तस्य वशे यतः तत्ते पादौ च सच्छब्दः सद्भिरेव प्रयुज्यते। कर्म सदशब्दः सत्ये साधौ साधौ जी जी सद्भिरेव प्रयुज्यते सद्भिः एव। सद्भिः सतां प्रयोगः। जी सद्भिः नाम पदवाक्यादिषु पारङ्गताः ये यथार्थं पदार्थविषये व्युत्पन्नाः तेभ्यः सदपदं सत्शब्दे साधुशब्दे वा सद् इति प्रयुज्यते। जी विपरीतेत्वसच्छब्दः कथ्यते वेदवादिभिः सचा सच्चा सच्च जगद्विश्वं शरीरं परमेष्ठिनः। वृक्षस्य मूलसेकेन शाखाः पुष्यन्ति वै यथा शिवस्य पूजया तद्वत् पुष्यत्यस्य वपुर्जगत्। नो चेत् सार्वात्म्यं न स्यात्। सार्वात्म्यात् सार्वात्म्यात् परमेश्वरस्य समर्जनेन अन्यानि प्रपञ्चावच्छिन्नं यत्किमपि विद्यते तत्सर्वं समर्जितं भवति। तत्र मूलनिषेचनन्यायेन। किन्तु एकैकं कृत्वा त्रिमूर्त्यादीनां पृथक् पृथक् कृत्वा सेचनेन तन्न भवति। जी हाँ। जी वृक्षस्य मूलसेकेन शाखाः पुष्यन्ति वै यथा शिवस्य पूजया तद्वत् पुष्यत्यस्य वपुर्जगत्। अस्य आत्मा जी आत्मा तस्याष्टमी मूर्तिः शिवस्य परमात्मनः व्यापिकेतरमूर्तीनां विश्वं तस्मात् शिवात्मकम्। अष्टमूर्ति इति प्रकरणम् अष्टमूर्त्याधिकरणं पुरा अस्मिन् यदि भवता पौर्वापर्यं विचार्यते अस्य सर्वादौ एव श्रीकण्ठाचार्येण अष्टमूर्त्याधिकरणं भवः शर्वः रुद्रः पशुपति उग्रः महान् भीमः ईशानः अष्टमा मूर्ति भवति। ईशान एव भवति। ईशान केषाञ्चित् मते यजमानमूर्तिः ईशानमूर्तिरेव भवति। जी तद्विषये किं लिखितम्? जी आत्मा तस्याष्टमी मूर्तिः शिवस्य परमात्मनः व्यापिकेतरमूर्तीनां विश्वं तस्मात् शिवात्मकम्। देहिनो यस्य कस्यापि निग्रहः क्रियते यदि अनिष्टम् अष्टमूर्तेः तन्नात्र कार्या विचारणा। तर्हि एव शैवाः कस्याप्यमङ्गलं न इच्छन्ति।
यतो हि अष्टमूर्तिः अष्टमूर्तयः किं वदन्ति भूरम्भान् जनलो निलोर् अम्बरमहर् भूरम्भान् शनलो निलोर् अनलो निलोर् इति किं वर्तते इत्येतत् मूर्त्यष्टकम् भूरम्भान् शनलो निलोऽम्बरमहत् श्लोक दक्षिणामूर्तिसूत्रस्य स्मर्यते न वा भूरम्भान् शनलो निलोऽम्बरमहर् इत्येतत् नान्यत् किञ्चन विद्यते विमर्शताम् यस्मात् परस्मात् विभो तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणा भूरम्भान् शनलो निलोऽम्बरमहरनाथो हिमांशुः यथा इत्येतत् मूर्तं हिमांशुः ईशानमूर्तिः सर्वानाहत्य एतात् अष्टमूर्तिव्यतिरिक्तं विभोः अन्यत् किमपि विमर्शतां दिशा किमपि अन्यत् न विद्यते तत्र एषु सत्सु येषां सार्वात्म्ये सति एषु अवच्छिन्नः एकस्मिन् देशे यदि कश्चित् अपक्रियते तस्य च नष्टं भाव्यते तो ईश्वर एव साक्षात् किम् अपकृतः भवति इति शैवागमे एवं लिखितम् जी अष्टमूर्तिषु एकापि मूर्तिः यद्वा अष्टमूर्त्यन्तर्गतेषु कस्यचित् अपि यदि अमङ्गलं भवति अनिष्टं भवति तो तेन परमेश्वर एव किं भवति अवहेलितः स्यात् अतएव शैवागमिका योगिनः सार्वभौम महाव्रता योगिनः अहिंसादौ अहिंसा द्विप्रकारा भवति सार्वभौमः सार्वभौम महाव्रताः और देशकालादि परिमिताः तो केषाञ्चित् कस्मिंश्चित् देशे न हिंस्यात् सर्वभूतानि तत्र कस्मिंश्चित् देशविशेषे भवति योगिनां भवति सार्वभौम महाव्रता सार्वभौम महाव्रतं भवति एतेषाम् अहिंसा शैवापि योगिसदृशा एव भवन्ति एभ्यः कस्मिंश्चित् देशे कस्मिंश्चित् काले कस्यापि अनिष्टं न भाव्यते नो चेत् ईश्वर एव स्वयम् अवहेलितः स्यात् अग्रे किं लिखितम् जी देहिनो यस्य कस्यापि निग्रहः क्रियते यदि अनिष्टमष्टमूर्तेः तन्नात्र कार्या विचारणा विचारणा तद् कस्यापि देहिनः यदि निष्टं भाव्यते अमङ्गलं भाव्यते तर्हि किं क्रियते अष्टमूर्ति परमेश्वर एव तेन अवहेलितः भवति तस्यैव अपचारः भवति नात्र कार्या विचारणा अत्र परमेश्वरस्य सार्वात्म्यात् कस्मिंश्चिदपि देशे कश्चिदपि यदि द्रूयते तेन परमेश्वरः एव कुपितः भवति इति अत्र मर्यादितम् जी सर्वोपकारकरणं सर्वानुग्रहणं तथा सर्वाभयप्रदानं च शिवस्याराधनं विदुः इत्यादिका अतः शिवस्य आराधनं सुलभानि विश्वपते ताम्बूलादव पुष्पाणि यस्माभिः बिल्वादीनि बिल्वपत्राणि समर्प्यन्ते तस्य किं परमेश्वरस्य गृहे न्यूनता वर्तते तन्ने विश्वाहङ्कृति पुष्पैः या पूजा सा पूजनं मत तद्वदिहापि सार्वात्म्यं सर्वज्ञत्वं सर्वकर्तृत्वं परमेश्वरस्य यदि अनुसन्धीयते तदैव भवति सा एव भवति पूजा जी अतः पठामि स्वामी चरणः अतः सर्वाकारत्वात् ब्रह्मणः सर्वं ब्रह्म इति शान्त उपासीत इति समञ्जसम् एव तस्मात् उपास्यत्वेन उपक्रमगतं ब्रह्मैव मनोमयत्वादिधर्मकं न च मनोमयत्वादिकं संसारिणो लक्षणम् उपास्याकार परिग्रहादस्य परिच्छेद संभवात् यदुक्तं क्रतुमयस्य जीवस्य प्रस्तुतत्वान् मनोमयो जीव इति तद् अयुक्तम् उत्पत्तिशिष्ट ब्रह्मावरुद्धायाम् उपासनायाम् अवान्तर प्राप्तस्य जीवस्य प्रवेशयितुम् अशक्यत्वात् यथा विश्वे देवावरुद्धायाम् आमिक्षायां वाजिनां न प्रवेशः अतो ब्रह्मैव मनोमयत्वादि धर्मवत्वेन उपास्यम् इति
उपक्रमगतं ब्रह्मैव मनोमयत्वादिविशिष्टम् इत्युक्ते अवान्तरसिद्धस्य जीवस्य प्रसंगो अनर्थकः स्यात्। अनर्थकः स्यात्। जी एतावता स्वामिनः एतावत्पर्यन्तं भाष्यम् आसीत् स्वामिनः। अच्छा, शिवार्गमुनिदीपिका भाष्यं वा? भाष्यं स्वामिनः। भाष्यगान् पृष्ठसंख्या सूच्यताम्। स्वामिनः पृष्ठसंख्या अस्ति वदामि स्वामिनः। जी पृष्ठसंख्या 301 301 PDF मध्ये पुस्तके वा? पुस्तके स्वामिनः PDF मध्ये 309 अस्ति। पट्यादि इतः आरभ्य एवं स्वामिनः मया भाष्यं पठितं समाप्ति यावत् अस्य सूत्रस्य समाप्ति। अच्छा, विवक्षितगुणोपपत्ति। अस्य शिवार्गमणिदीपिका एतावता किं श्रीकण्ठभाष्यम् अधीतम्? जी श्रीकण्ठ भाष्यं पठितं स्वामिनः। अच्छा जी। उपदेशो वामदेवादेव। किञ्चित् आमीक्षा इत्यस्य मीमांसायाः दृष्टान्तम् आसीत्। जी दृष्टान्तः मीमांसायाः वैश्वदेव आमीक्षा इति कृत्वा किमपि अस्ति स्वामी। वैश्वदेव आमीक्षा तत्र वैश्वदेव आमीक्षा अजतस्य क्रतुमयोऽयं पुरुषः तस्मात् क्रतुकुर्वीत इत्यादि मनोमयः इत्यादि छान्दोग्योपनिषदि अस्मिन् मनोमय इत्यादि क्रतुमय इत्यादि पदानां ब्रह्मपरत्वम् एव वर्तते, जीवपरत्वं नहि इति तावता राद्धान्तितम्। जी काय भगवान? प्राणाधिकरणं जातम् इदानीं किन्तु अत्र आगमिकानां मते जडाजडप्रपञ्चात्मकं तस्य ये भवति तत्र एकः अजडप्रमात्रसिद्धिः तत्र वर्तते ग्रन्थः। अजडात्मा अजडात्मा निषेधं वा सिद्धिं वा विदधेत कः? अजडात्मा अजडात्मा निषेधं वा सिद्धिं वा विदधीत कः? तत्र अजडात्मा इत्यस्य अजडात्मा चैतन्यः बुद्धिमान् इति अर्थः। कैश्चित् अजडात्मा अजडात्मा अर्थात् जाड्यविहीनः चैतन्यं तस्य सिद्धिः निषेधं वा कोऽपि कर्तुं न शक्नोति। एवं विधोऽपि अर्थः केनचित् कृतम्। कस्मिंश्चित् आङ्ग्ल अनुवादे मया दृष्टः। तत्र अजडात्मा निषेधं वा सिद्धिं वा विदधीत कः इति अजडप्रमात्रसिद्धिति नामधेये ग्रन्थे उद्बलदेवाचार्येण एवं प्रतिपादितं। तत्र एकान्ततः अत्र यतोहि पाशुपतमतं मतस्य प्राधान्येन एव अस्य ग्रन्थस्य अध्ययनं भवति। जी तो एकान्ततः तर्कशास्त्र प्रतिविज्ञाशास्त्रे यद्यपि जडत्वं व्याव्रियते, सोमानन्देन तु लिखितं। सोमानन्दादिभिः तत्र जडत्वे जडे घटे भी जडता नास्ति। परमेश्वरः यथा मृत्पर्यन्तं परमेश्वरः 35 तत्त्वान् व्याप्नोति, जडं घटं च व्याप्नोति, तेनैव घटेन मम भवन निर्माणं मम कार्यं नास्ति, जलाहरणं मम कार्यम् इति विवेकः घटादिषु अपि
दृश्यते घटस्य स्वात्मानं जानाति अतएव जडत्वं घटस्यापि नास्ति जडसत्ता नैव भवति। जी। कर्तरी ज्ञातरी स्वात्मन्यादि सिद्धि महेश्वरे अजडात्मा निषेधम व सिद्धिम वा। वा विदधीत कः तो अत्र 309 अस्य अग्रिमं अधिकरणं समाप्तं। जी। प्रवृत्तप्रसिद्धोपदेशः अस्य टीका स्वामितृणः अवशिष्टम् अस्ति स्वामी। अच्छा जी। किञ्चित् पठ्यतां टीकातः। जी। अस्यैव पठामि स्वामितृणः शक्त्यादि च पृथिव्यन्तं स्युः तत्त्वसमुद्भवम्। हाँ इतः अग्रे पठ्यताम्। वायुसंहितायां च जी। अच्छा अत्र किं लिख्यते शक्तिराद्या नित्यसिद्धायाः शक्तिः आद्य उन्मेषः प्रज्ञा च तस्मात् सृजता पुराणी इति प्रसिद्धः। जी। आद्यः उन्मेषः भवति सशिक्षात्मकः। निस्तरङ्गे तरङ्गायमाना शक्तिः तस्या आद्यः उन्मेषः स्वेच्छाया प्रथमात्रुपि आद्यः उन्मेषः भवति इच्छायाः इच्छाशक्तेः प्रथमात्रुपि। जी। तो यतो हि सर्वं तया एव अधिष्ठितं सम्पूर्णं विश्वजातं सा सर्वं व्याप्नोति स्वेच्छाया प्रथमात्रुपि। अत्र सा एव अद्भ्यः पृथिवी इति श्रवणात् तत्त्वेषु चरमकार्यभूता भूमिः। अद्भ्यः पृथिवी ये आकाश तस्माद् वा एतस्मात् आत्मना आकाशः सम्भूतः इति क्रमेण अद्भ्यः पृथिवी। जी। अत्र अद्भ्यः पृथिवी यत्र प्रायशः येभ्यः कृष्णयजुर्वेदः कृष्णे तैत्तिरीय ये श्वेताश्वतर कृष्णयजुर्वेदस्य उपनिषत् वर्तते श्वेताश्वतर शाखा। जी। तस्मिन् अस्माकं पाठात् अद्भ्यः संवृतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताग्रे। जी। अद्भ्यः संवृतः पृथिव्यैरसाच्च विश्वकर्म तत् अद्भ्यः पृथिवीं संभरति। जी। अद्भ्यः संवृतः पृथिव्यैरसाच्च किं वर्तते समवर्तताग्रे विश्वकर्मणः विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति इत्यादि। अद्भ्यः संवृति पृथिवी नाम अद्भ्यः जलाद् पृथ्वी इति श्रवणात् तत्त्वेषु चरमकार्यभूता भूमिः। आकाशाद् पुरुषः तस्मादयं पुरुषः अन्नरसमयः। तो अत्र पृथिव्याः अनन्तरं भवति पुरुषः अन्नरसमयः। यदन्नेन तिरोहति इत्यादि श्रुत्यन्तरेण किन्तु आपाततः पृथिव्याः एव किं भवति चरमकार्यत्वम्। तत्र मृदाकुम्भारिकं यथा इत्यनेन मृदघटन्यायेन शक्तिकार्यस्य कृतनस्यापि प्रपञ्चस्य परमेश्वरा पृथक् सिद्धिः अपृथक् सिद्धिः दर्शिता। जी। मृदघटन्यायेन यथा उपादानभूता मृत्तिका मृदा घटः नाम नास्ति किमपि कश्चित् पृथक् एवमेव परमेश्वरेण सम्पूर्णं प्रपञ्चम् अधिष्ठितं। परमेश्वर व्यतिरिक्तं किमपि नास्ति। एवं सकलप्रपञ्चाकारपरिणामिनी परमाकाश परमानन्दरूपा पराशक्तिः अपृथग्भावेन परब्रह्माश्रिता इति दर्शिता। ब्रह्मानन्दवल्यां स्वामिचरणः प्राप्यते। आकाशाद् वायुः वायुरग्निः अग्निरापः अद्भ्यः पृथिवी। एवं सकल प्रपंच परिणामी कथम एवं भूता परब्रह्मा भिन्ना परब्रह्म भिन्ना सा यद अद्वैतम यद्वैत ब्रह्म इति इदं वावतद्योऽयं बहिर्धा पुरुषादाकाश आनंदो ब्रह्म
इत्यादि श्रुतिषु ब्रह्म इति व्यपदिश्यत इति आकांक्षायां परब्रह्मणः परब्रह्मत्वं सर्वज्ञत्व सर्वकारणत्वादि उपलक्षितं ज्ञानक्रिया शक्त्यादि अनन्ताकार विजृंभणशालिन्यां तस्यामेव आयत्तम् इति अंतरंगत्वेन अभेदोपचारात् सापि तथा व्यपदिश्यत इति प्रदर्शयितुं तस्या शक्ति परमेश्वराश्रितायाः परब्रह्म आश्रितायाः शक्तिरेव ज्ञानशक्त्यादि अनन्तशक्तिरूपत्वे प्रदेशान्तरस्थं वायुसंहितावचनम् उदाहरति परा इति। ई परा नाम परास्य शक्ति विविधैव श्रूयते स्वाभाविकी ज्ञान बलक्रिया च। अस्य परमेश्वरस्य त्रिविधा विहाकार विजृंभण क्षमा जी परास्य शक्ति विविधेषु इति अत्र परायाः विवर्तत्वं विविधा वैविध्यं प्राप्ता एका एव शक्तिः तत्तज्ञाने इच्छा क्रियाचित् परा इत्याचित् इत्यादि भेदेन पंचधा भेदमापन्नाः सति अपि वस्तुतः एका एव। तर्हि एव प्रोक्तं परा अस्य शक्ति अस्य एका परा शक्तिः विविधा इति श्रूयते। तो तेन विविधभावापत्या शक्तेः नानात्वं न भवति। तत्र किमासीत् अस्मिन् शैवपरिभाषायां और सही परिभाषायाः उपजीव्यम् एतत् तस्य बहुशास्त्रार्थः प्रवृत्तः। शक्तीनां पार्थक्यं स्वतः अपि स्वगतभेदः नास्ति और स्वातन्त्र्यशक्तेः इच्छाशक्तेः परमेश्वरेण अपि भेदः नास्ति। अतः किन्तु अत्र केवलं ये शिष्याणां बुद्ध्यादौ अवताराय एवं उक्तं परब्रह्माश्रिता शक्तिः। का सा शक्तिः? पराशक्ति। सा एव विविधा नानाकारतां प्राप्ता। तस्यामेव आयत्तं वित्यन्तर्गत्वेन अन्तरङ्गत्वेन भेदोपचारात् सापि तथा व्यपदिश्यत इति प्रदर्शयितुं तस्या एव ज्ञानक्रियाशक्त्यादि अनन्तशक्तिरूपत्वे प्रदेशान्तरस्थं वायुसंहितावचनम् उदाहरति परा इति। वस्य प्रबोधानन्दरूपिणी प्रकृष्टो बोधः प्रकाशः आनन्दः और परमाकाशः आनन्दः। प्रबोधानंद इत्यस्य प्रकाशानन्दाभ्याम् अविदितचरी मध्यपदवी प्रकाशः आनंद इत्यस्य अन्तर्वर्ती भवति नादस्य संसर्पणम्। तो येषां मते अप्पय्यदीक्षित मते प्रकाशः भवति प्रकाशो हि न प्रकृष्टो बोधः प्रकाशः और समन्तात् परमाकाशः आनन्दः। प्रकाशानन्दः प्रकाशः बोधः प्रकाश आनन्दः आनन्त्यम् आकाशः। अत्र उपनिषत् सिद्धान्तम् अपि यथावत् उरीक्रियते। यद् एष आकाश आनन्दः न स्यात् आकाशपर्यायत्वात् आनन्दस्य आकाशोऽपि पुनः अत्र परमाकाश एव परमाकाशे एव अभिप्रेतः स एको ब्रह्मणो आनन्द इत्युक्तो पठ्यते। निरतिशयानन्दः निरतिशयानन्दः तद्रूपिणी शक्तिः वस्तुतः एकैव सती ज्ञातव्येष्टव्य कर्तव्य स्रष्टव्य पालनीय संहार्य बद्धव्यानुग्राह्यादि प्रतियोगी भेदात् ज्ञानेच्छा क्रिया सृष्टि पालन संहार तिरोधानानुग्रह शक्त्याद्यनन्ताकारेण भाति। एका सती बहुदिशो बहुदोषो व्युच्छस्य जीर्णा त्वं जरयसि सर्वमन्यत्। ये श्रुति वर्तते। जी यथैकैव भानोः प्रभा तदपृथक् सिद्धा मंडलरूपेण त्रैलोक्यं व्याप्य स्थिता द्रावणीय शोषणीय दहनीय जतु जलतुलादि प्रतियोगी भेदाद् द्रावण शोषण दाहता परस्फोट शक्त्याद्यनन्ताकारेण व्यपदिश्यते तद्वद इत्यर्थः। जतु भवति चपड़ा लाख इति देशभाषायां। जी लाखे किं भवति? द्रावणम्। उष्णतायाः वह्नेरसंयोगे सति जतुः द्रवति तद्भवति द्रावणीयम्।
शोषणीयं किं? शोषणीयं जलम वायुवादिभिः और वह्नेः संयोगात् जलम शुष्यते। शुष्यते। जी। शोषणीयम हम्म, अग्रे किं? शोषणीयम जलवत् जल दहनीय दहनीयम तूल तूल राशि ये कॉटन रुई इति पदवाच्यं। तो एका एव शक्तिः अस्य तदपृथक् सिद्धा मण्डलरूपेण त्रयित्वं त्रैलोक्यं व्याप्य स्थिता। त्रैलोक्यं व्याप्य स्थिता। कथं स्थिता? जतुरूपेण यथा ये द्रावणीयत्वं द्रावणीयरूपेण यथा जतुः एवम् अस्य पदसङ्गतिः स्यात्। जतुवत् द्रावणीयं, जलवत् शोषणीयम् और तूलादिवत् दहनीयम् इत्यादि प्रतियोगी भेदात् द्रावण शोषण दाहकता दाहता अपस्फोटन शक्त्यादि अनन्ताकारेण तत्र केवलम् एतावत् केवल एषु एव परिमिता सा शक्तिः नास्ति, किन्तु स्फोटन शक्त्यादि प्रस्फोटन शक्तिः प्रस्फोटनम् अपि शक्तिः स्फोट शक्तिः एव कतिविधः भवति। अष्टौ स्फोटाः कति सन्ति? वर्णस्फोटः, पदस्फोटः, वाक्यस्फोटः, अखंड वर्णस्फोटः, अखंड पदस्फोटः, अखंड वाक्यस्फोटः, अखंड वर्ण पदवाक्यस्फोटः एवं कतिविधा नवविधा स्फोटाः। स्फोटाः कति सन्ति रामसलाई महाभाग? अष्टौ अष्टविधा सर। अष्टविधा स्फोट। पद वर्ण वाक्य जाति व्यक्ति और सखंडाखंड भेदेन अष्टौ। जाति व्यक्ति वर्ण स्फोट पद वर्ण पद वाक्यम वाक्यम और जाति व्यक्ति, तो जाति तो अखंड ही हो व्यक्ति और वर्णोपि अखंडाः अतः तत्र भेदाः न भवन्ति। वाक्ये पदे हो सखंडाखंड भेदेन दत्ति पक्ष भेदाः नौ अष्टौ संपदाः अष्टौ स्फोटाः। अष्टौ। अष्टौ स्फोटाः। तो तत्र स्फोट अपस्फोटनादि तत्र अपस्फोटनम् अपि स्फोट एव सङ्केतः वर्तते इत्यादि अनन्ताकारेण व्यवतिष्यते तदवदित्यर्थः। अत्र अर्धे मूलश्रुतिम् उदाहरयति परास्य। अत्र शक्तिरित्येकवचन औपाधिकं विविधत्वप्रतीतिं विविधत्वम् इति स्पष्टम्। एतद् औपाधिकमेव विविधत्वमेव रुद्र इत्यादिषु उच्यते। एक एव रुद्र न द्वितीयाय तस्थु इत्यनेन एवं सूच्यते। अग्रे पठ्यताम्। सर्वप्रकारेण परब्रह्मोपकारकत्वम् अपेक्षालङ्कारेण दर्शयति। किं बहुना इति सकलादिचित् प्रपंच एव महाविभूतिः परब्रह्मणः महदैश्वर्यं महासंवेदिति महत्शब्द संवेदादिषु त्रिषु अपि संबध्यते। ततश्च तस्या भाषा सर्वमिदं विभाति इति श्रुतेः सकल प्रपंचावभाषक महासंविद्रूपा एतस्यैव आनन्दस्य अन्यानि भूतानि मात्राम् उपजीवन्ति इति श्रुतेः सकल प्रपंच वैषयिक आनंद शीकर नीकर समुद्रायमाण परमानंद रूपा तथा हितां समाश्रित्य संतोन्ये सा स्वतः सती इति शिवशास्त्रोक्त रीत्या घटः सन् पटः सन् इत्यादि रूपेण सर्वप्रपंचानुविद्ध महासत्ता रूपा च इत्यर्थः। ननु सर्वरूपं च गुणश्चेति कथं भिन्नत्वेन गुणैकरूपत्वादि इत्याशंक्याः तद्व्यतिरेकेण इति। ब्रह्म हि स्वमात्र प्रकाश ज्ञप्ति रूपं निर्विकारं तस्य सर्वज्ञत्व सर्वकारणत्वादिकं शक्त्यपेक्षम् इत्यर्थः। सर्वगतत्वं व्यापकत्वं तदपि व्यापक स्वभाव शक्त्यायतम् एवं प्रभारूपायाः शक्तेः व्यापकत्वाभावे प्रभावतः परब्रह्मणः ताम् अतिलङ्घ्य देशान्तरव्यापना योगात्
यद्वा सर्वगतत्वं सर्वत्र गतिमत्वं प्रसिद्धं हि पूजायाम् आवाहन विसर्जन कालयोः हृदय अस्माभिरधीतं तत्र सर्वगतत्वम् इत्यस्य उभयविधो अर्थः। सर्वगतत्वं नाम सर्वगतत्वं सर्वव्यापकत्वम्। अपरो अर्थः सर्वगतस्य गम गम गत्यर्थ धातुः तत्र आवाहनादिविधौ अग्रे वक्ष्यति कौर्मपुराणादौ यद् कश्चित् आगमशास्त्रस्य वचनम् उदाहरति। कामिकागमे परमेश्वरस्य आवाहितो भव, संस्थापितो भव, सम्मुखो भव, गुण्ठितो भव, सुप्रसन्नो भव। तत्र सर्वव्यापकत्वानुसन्धानं सर्वव्यापकत्वपक्षे सर्वत्वं सर्वगत्वं। द्वितीयः परमेश्वरः स्वमहिम्नि अवस्थितः आनन्दे स्वविश्रान्तौ स्थितस्य स्वप्रकाशात्मना स्वसंविदाकारतया अवस्थितस्य परमेश्वरस्य लिङ्गविग्रहादौ अवस्थानं तत्र भवति। तत्र परमेश्वरस्य गमागमः भवति। आवाह्यते तदनन्तरं विसर्जनं क्रियते। गच्छ गच्छ सुरश्रेष्ठ यत्र ब्रह्मादयो देवा तत्र गच्छ यथा सुखम्। तो तत्र परमेश्वरस्य सर्वव्यापकत्वपक्षे सर्वगत्वं, द्वितीयः गमागमत्वपक्षे सर्वगत्वम्। उभयोः विचारः अस्माभिः पुरा कृतम्। यः इदानीं मितः पठ्यते। ब्रह्मणः सर्वकारणत्वहेतुना सर्वानुप्रवेशः सावदसिप्यति। सर्वकारणत्वे सति सर्वकारणत्वम् अभिन्ननिमित्तोपादानकारणत्वं यद्यपि तत्र न स्वीकृतं तथापि अभिन्नत्वात् उपादाननिमित्तकारणानां कारणयोः अभेदात् यथा मृता सर्वं घटं व्याप्तं तथैव परमेश्वरेण सर्वम् अधिष्ठितं व्याप्तम् इति ऊहितुं शक्यते। कथं? जी स्वामी। तो ततः तत्सृष्ट्वा तदेवानुप्राविशद्दिति श्रुतेः तत् सर्वनियन्त्रित्वं सिद्ध्यति अन्तर्यामितया। यः पृथिव्यामन्तरे सञ्चरन् यः पृथिवीं वेद यं पृथिवी न वेद इत्यादि अन्तर्यामि ब्राह्मणे अन्तर्यामी भवति अन्तः प्रविश्य यः नियमति। तत्र भागवते वर्तते योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम्। तत्र अन्तः प्रविश्य वागादि प्रपंचम नियमयति। अन्यासहस्रचरण श्रवणत्वगादीन् एवमेव पृथिव्यादिषु व्याप्तः सन् परमेश्वरः एतान् नियमयति। अन्तर्यामितया प्रविष्टः परमेश्वरः एतान् किं करोति? नियमयति। नियन्त्रित्व शरीरत्वशरणात् श्रवणात् सर्वस्यापि प्रपञ्चस्य नियन्तृ शरीरत्वशरणात् श्रवणात् इदमेव जगज्जन्मादिकारणत्वहेतुना परम्परया सिद्ध्यत् सर्वशरीरत्वम् इति सर्वात्मत्वं विवक्षितम्। तो सर्वशरीरत्वं सर्वात्मत्वं। दृश्यं शरीरं दृश्यं नाम परमेश्वर दिशा यत्किमपि दृश्यजातं तत्सर्वं तस्य शरीरं भवति। अनया रीत्यापि सर्वात्मत्वं सिद्ध्यति। ब्रह्मणो विद्वान् ब्राह्मणो बृहस्पति सवेन यजेत इत्यादि लौकिक वैदिक व्यवहारेषु शरीरवाचि शब्दानां शरीरी पर्यन्तत्व दर्शनात् इति भावः। परमेश्वरस्य सर्वविदं ब्रह्म यद्वा सर्वं खल्विदं ब्रह्म इति समानाधिकरण्य निर्देशः तावत् उपपादकं भवत्येव। ब्रह्मणः सर्वत्वं प्रपञ्चस्य सर्वत्वम् उभयोः समानाधिकरण्येन सर्वत्वम् आहत्य ब्रह्मणः सर्वरूपत्वं सिद्ध्यति। शोभनम्? जी। ब्राह्मणो विद्वान् ब्राह्मणो बृहस्पति सवेन यजेत। तत्र ब्राह्मणो विद्वान् ब्राह्मणो बृहस्पति सवेन यजेत। ब्राह्मणानां बृहस्पति सवे अधिकारः, किन्तु राजसूये और अश्वमेधे अधिकारः नास्ति। ब्राह्मणानां राजन्यानां बृहस्पति सवे अधिकारः नास्ति। तत् ब्राह्मणो विद्वान् विद्वान् नाम तेषु अधिकृताः ब्राह्मणाः बृहस्पति सवेन यजेत। तो अत्र ब्राह्मणो विद्वान् ब्राह्मणः
इति लौकिकवैदिकव्यवहारः शरीरशब्द वाचिशब्दानां शरीरी पर्यन्तत्वदर्शनात् इति भावः। वादिना तन्न स्वीक्रियते स्यादेतत् शरीरवाचिनां शरीरपर्यन्तत्वम् असिद्धम्। ब्राह्मणो विद्वान् ब्राह्मणः बृहस्पतिसवेन यजेत तत्र ब्राह्मणः ब्राह्मणशरीरः यस्य स ब्राह्मणो विद्वान् तत्र ब्राह्मणः बृहस्पतिसवेन यजेत तत्र उभयोः शरीरी और शरीरवाचिनां शरीरपर्यन्तत्वं न सिद्ध्यति। जी शरीरमस्येति तथानुशासना भावात्। ये शरीरित्वं शरीरः शरीरं शरीरित्वम् इति ये तत्रापि त्वत्वसम्बन्धे वाच्यम् इति वार्तिकं वर्तते। संबंधे शरीरित्वम् और शरीरं तत्र उभयोः ऐक्यं न सिद्ध्यति। अनुशासनाभावात् लौकिकवैदिकव्यवहारयोः शरीरात्मभ्रमसिद्ध्यर्थ सिद्धार्थम् अवलम्बनत्वोपपत्तेः। लौकिकवैदिकव्यवहारयोः शरीरात्मभ्रमसिद्धार्थावलम्बनत्व उपपत्तेः। लौकिकव्यवहारे तथापि किं वर्तते अहं प्रतीतिरप्येषा शरीराद्यवसायिनी युक्तं कारिकासु उत्पलदेवाचार्येण। तो लोकव्यवहारे शरीरं नाम लोकव्यवहारे यत्र को का भवान् इति पृष्टे सति तो अमुकोऽहम् अमुकस्य सूनुः तत्र शरीरम् उद्दिश्य एव आत्मानं परिचाययति। कथम्? जी स्वामिचरण। लोकव्यवहारे भी लोके वेदे लोक वैदिक लौकिक वैदिक व्यवहार योग्य व्यवहारयोः शरीरात्मत्व भ्रमसिद्धार्थावलम्बनत्वोपपत्तेः। शरीरात्म भ्रम सिद्धार्थ अवलंबनम तत्र उपपन्न अस्ति च भ्रम सिद्धार्थावलंबनयोः वैदिक व्यवहारा उत्ताना वै देवगवा वहन्ति। ये उत्ताना व देवगवा वहन्ति इति ये अस्मिन्नपि वर्तते नैषधचरित्रे। ये उत्तानगायाः ये सुरभि कामधेनुः आकाशे उत्ताना वहति चलति। तर्हि उत्तानगा अस्य नाम अविधपर्यायः उत्तानगा। उत्ताना वै देवगवा वहन्ति इत्यादि यथा च तथा च पर्यायेण सुरतिर्यगादि सर्वदेहेषु आत्मभ्रमयति जीव एव सर्वं खलविदं ब्रह्म इत्ययं भ्रमसिद्ध सारवात्म्य निर्देश उपपद्यते। न तु परब्रह्मणे शरीरकत्वं मात्रवती शरीरकत्वमात्रवती तत्तादात्म्य भ्रमरहित इत्याशंक्याः यथा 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 नीलशब्दो न केवलं स्वस्यैव वाचकः किन्तु स्वविशेषस्य उत्पन्नस्यापि वाचकः एवं प्रपञ्चः ब्रह्म परब्रह्म शब्दः न केवलं परमेश्वर शब्दः न केवलं स्वस्य वाचकः किन्तु प्रपञ्चात्मकत्वेन वर्तमानस्य सार्वात्म्यस्य अपि वाचक। उत्तानमेवास्य वलक्षकुक्षिं पठ्यताम् अस्य पाठः क्रियते। उत्तानमेवास्य वलक्षकुक्षिं देवस्य युक्तिः शशङ्कमाः तेनादिकं देवगवेष्वपि स्यां श्रद्धालुरुत्तानगतौ श्रुतायाम्। अत्र वैदिकं वर्तते। वैदिके व्यवहारे लौकिकवैदिकव्यवहारयोः शारीरात्मभ्रमसिद्धार्थावलम्बनोपपत्ते। तो भ्रमसिद्धार्थावलम्बनयोः वैदिकव्यवहारः उत्ताना वै देवगवा वहन्ति। वैदिकव्यवहार लौकिकव्यवहारः किं वैदिकव्यवहारे भवता किं लिखितं वैदिकव्यवहारे उत्तानमेवाद्य यत्र लौकिकव्यवहारः स्यात् उत्तानमेवास्यवलक्षकुक्षिं देवस्य युक्तिं शशङ्कमाः
तेनादिकं देवगवीष्वभिस्यां श्रद्धालुत्थानगतौ श्रितायां जी स्वामिचरण। ये नैषधे वर्तते। जी जी नैषधीये अस्ति स्वामिचरण। तो नैषधे उत्थानस्य उत्थानगतिः लौकिके विपक्षे, अत्र लौकिकः पक्षः काव्ये, वैदिके पक्षे उत्थाना वै देवगवा वहन्ति। तथा च पर्यायेण सुरनरतिर्यगादिषु सर्वदेहेषु आत्मा भ्रमवति जीव एव सर्वं खलुदं ब्रह्म इत्ययं ब्रह्मसिद्ध सारवात्मनिर्देश उपपद्यते। न तु परब्रह्मणि सर्वशरीरकत्वम् आवहति मात्रवती तत्तादात्म्य भ्रमरहित इति पूर्वपक्षः आशंक्य आह। यथा स्वस्य स्वीयस्य स्वाभिधेयस्य नीलस्य, यथा नीलफल इति नीलस्य नीलत्वं स्वस्यापि वाचकः और स्वविशिष्टस्य उत्पलस्यापि वाचकः भवति नीलत्वम्। एवमेव प्रपञ्चावच्छिन्नस्य और प्रपञ्चोत्तीर्णस्यापि वाचकं वाचक भवति परब्रह्मणः वाचकः भवति परमेश्वरः। अस्य विचारः श्वः क्रियते। ये तत्र एकः श्लोकः चिद्गणचन्द्रिकाया अपि विचार्यते। वेदान्तिमते तु आरोपिताकारस्य अणुमात्रम् उपश्लेषः न भवति वेदान्तप्रक्रियायाम् अद्वैतप्रक्रियायाम्। ईश्वराद्वैतप्रक्रियायां परमेश्वरशक्तिरेव परमेश्वराभिन्ना परमेश्वरशक्तिरेव तत्तत्रूपं बिभर्ति। न तु स्वातन्त्र्येण, न तु परमेश्वर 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 बिना परमेश्वरं बिना। अतएव परमेश्वर भावं परमेश्वर एव शक्त्या परमेश्वराश्रिता शक्तिरेव एवं विधः विलसितम्। अच्छा जी, इदानीं 37तमः एकः श्लोकः उद्घाट्यते। इदानीं तस्याः उपर्युक्तायाः शक्तेः अच्छा ये क्रमप्रदर्शन प्रत्यभिज्ञादर्शनरीत्या प्रत्यभिज्ञादर्शनरीत्या एकस्तु क्रमः क्रमसिद्धान्तेऽपि उद्योगावभासनचरणालङ्घ्रास इति क्रमः वर्तते। अपरः भवति सृष्टिस्थितिलयतिरोधान सृष्टिस्थितिलयतिरोधा अनुग्रह इति पंचक्रम। तो प्रत्यभिज्ञादर्शन रीत्या निरुपादानस्य अर्थजातस्य इच्छा प्रत्यवमर्श रूपस्य जगतो अवभासः स्वभावविलास एव। अजातवाद प्रक्रियायामपि देवस्येषु स्वभावोऽयम् आप्तकामस्य कास्पृहः। तो तत्र जगतो अवभासः परमेश्वरस्य विलासमात्रम्। इदानीं तस्याः शक्तेः नित्यत्व प्रसाधनपूर्वकं व्यवहारोपयोगित्वस्थापनाय स्वातंत्र्य विजृंभण रूपायाः कल्पनायाः स्वात्मरूपत्वम् एव प्रत्याययितुं प्रणमामि स्वामीपादः। हाँ भगवन्, ये भवतां तत्र बहु कोलाहलं वर्तते, म्यूट् क्रियताम्। इदानीं तस्याः शक्तेः नित्यत्वप्रसाधनपूर्वकं शक्तेः नित्यत्वं नित्यापि सा जगन्मूर्ति किं वर्तते चण्डीपाठे। तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम। जी स्वामीचरण। हाँ वर्तते देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा नित्यापि सा जगन्मूर्ति तथापि तत्समुत्पत्तिर्बहुधा श्रूयताम्। तो एवं अत्रापि नैक रीत्या प्रतिपादिता या शक्तिस्तु अत्र कालसंकर्षिणी इव कालसंकर्षिण्याः इव प्रशस्तिपरोऽयं ग्रन्थः। तस्याः शक्तेः नित्यत्वं साधितं। कालाग्निरुद्रः लयमेति यस्या कालाग्निरुद्रः जगतीं स्वस्मिन् प्रविलाप्य तस्मिन्
प्रविला स्वात्मानं तस्मिन् स कालाग्नि रुद्रश्च देव्यां प्रविलापयति। हरि उक्तं विश्वघसमरमहच्चिदोत्कटं व्यामृशामि युगमादिहंसयो व्यवहारोपयोगित्वस्थापनाय स्वातंत्र्य विजृंभणरूपायाः कल्पनायाः स्वात्मरूपत्वम् एव प्रत्यायितुं प्रक्रमते। यहापि शक्तेः प्रत्यवमर्शात्मकत्वात् शक्तिः स्वात्माभेदेनैव अभ्युपगम्यते। अहं देवी न चान्योस्मि ब्रह्मैवाहं न शोकभाग् इति स्वात्माभेदेन भगवत्याः स्वात्मा रूपत्वमेव प्रत्याययितुं प्रक्रम्यते। चञ्चला तडिदिवाक्रमं परा चलात् क्रमं परा स्पन्दवृत्तिलहरी तवाम्बया स्पन्दवृत्तिलहरी तवाम्बया सोदयात् प्रभृतिकल्पनां विना सोदयात् प्रभृतिकल्पनां विना वृत्तिभिस्त्रिसृभिरुज्जिता सकृत्। वृत्तिभिस्तिसृभिरुज्झिता सकृत्। ये तडिदिव अक्रमं परा, यदि तडित भवति तत्र तत् इत्यनि निमिषद आ अर्थात् तत्र कालादिनिर्बन्धेन त्रिकालातीता या शक्तिर्भवति, कालत्रय अनवच्छिन्ना या शक्तिः सकृदेव विभाति वयमात्मा तत्र तडिदिव तडितवत् तडितरेखा हिरण्यलेखा अपि लेखा नाम ये विद्युल्लेखा हिरण्यलेखा दिव्याः बीजमन्त्रस्य हिरण्यलेखा इति नाम तडिगेव भवति। हृदि लेखेव जागर्ति लेखा नाम तडितलेखा विद्युल्लेखावत् सकृत् विभाति। अति हृदयम् इति अनाहतपर्यायः अपि भवति, सहस्रारस्य अपि पर्यायः हृदयम् एव भवति। स्पन्दवृत्तिलहरी तवाम्बया स्पन्दवृत्ति हे अम्ब तव स्पन्दवृत्तेः या तडिदिव अक्रमं सृष्टि स्थिति लय इत्यादीनां तु अधस्तनीयेषु चक्रेषु भवति। मूले भवति सृष्टिः, स्वादिष्ठाने स्थितिः, अत्र अनाहते तत्र भवति मणिपुरे संहारः, और अत्र भवति अनाहते भवति तिरोधा, और अनुग्रह भवति विशुद्धौ। किन्तु तटिर्लेखा आज्ञाचक्रे तडिदाकारतया विराजमाना भवति अक्रमः क्रमवर्जिता। या स्पन्दवृत्तेः स्पन्दवृत्तिलहरी या भवति सोदयात् प्रभृति कल्पनं विना अर्थात् तस्मिन् कल्पना भवति। कल्पना अर्थात् विकल्पः, कल्पना विकल्पप्रहाण विकल्पवर्ज्या या भवत्याः स्वसंविदाकारतया अवस्थितिः कल्पनां विना कल्प्यते अर्थात् तस्मिन् जगदादि जगदवैचित्र्यकल्पना यस्मिन् न भवति सा भवति कल्पनां विना। वृत्तिभिः त्रिसृभिरुज्जिता सकृत् त्रिभिः वृत्तीनां त्रिभिः वृत्तिभिः तत्र वृत्तिभिः त्रिभिः अत्र त्रिभिः वृत्तिभिः इत्यस्य वृत्तया पञ्चतयाः भवन्ति। प्रमाणात् त्रिभिः नाम विकल्प विपर्यय और निद्रा। त्रिभिः केवलं प्रमाण और स्मृत्याकारा या उपरि किं नाम सहस्रारे पदवे तरिल्लेखा तन्वीं तपनशशि वैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कला। षण्णामपि षट्चक्रोत्तीर्णा या भगवत्याः कलनस्वरूपिणी त्रिभिः वृत्ति यत्र पश्यन्ति मध्यमा वैखरी इत्यर्थः कृतम्। मध्यमा वैखरी मध्यमा पश्यन्ति इति वृत्तिम् उज्झिता वृत्तिः यत्र न सन्ति विशुद्ध स्वसंविदाकारतया परारूपेण अवस्थिता या सहस्रारे भगवती विराजमाना सा एव भगवत्याः किं तवाम्ब तव स्पन्दवृत्ति लहरी तव स्पन्दनस्य वृत्ति स्पन्दाकारायाः वृत्तेः लहरी। स्पन्दः नाम भवति भगवत्याः संवित् स्फुरत्तावादे संवित् शक्तिः सर्वव्यापिनी भवति स्पन्दरूपे। तो अत्र आद्यः स्पन्दः प्रथमा त्रुटिः इच्छायाः स्पन्दस्य प्रथमा त्रुटिः भवति सहस्रारे तटिल्लेखारूपेण वर्तमाना। सा वृत्तित्रय अर्थात् वागस्य
त्रिविधा वाग् अतीता यद्वा त्रिविध वृत्तिः विकल्प विपर्यय और निद्रा इति वृत्तित्रयं विहाय प्रमाणाकारा वृत्तिः और स्मृति वृत्त्या संयुक्ताः सकृतैव विभाति तया आत्मनः प्रत्यवमर्शः भवति सकृद्विभातोऽयम् आत्मा तत्र कालस्य अत्र भवति दृश्योच्छेदप्रकरणे कालः अत्र विशिष्टं वर्तते ज्ञानाधिकरणक्षणम् एव अत्र तडिल्लेखाकारेण भगवत्याः स्वरूपम् उपास्यते योगिभिः शाक्तयोगिभिः सकृद्विभातोऽयमात्मा इतिवत् सकृतशब्दो नित्यपर्याय इति न तिरोहितं प्रेक्षावतम् उपरि अपि सकृतशब्दः तत्र सकृतशब्दः नित्यत्वपर्यायेन नित्यं विभाति तलिल्लेखात् तन्वीं तपनशशि वैश्वानरमयीं निषण्णाम् अत्र वैश्वानरमयीम् अत्र मयटित्यनेन तपन शशि वैश्वानरः तत्र अग्नि सूर्यस्य चन्द्रमसः वह्नेः च मण्डलम् अर्थात एतासां वृत्तिं विहाय वृत्तिम् अतीत्य या तडिल्लेखारूपेण भगवती विराजमाना सा एव भगवत्याः स्पन्दलहरी इति भवति श्रवणम् जी स्वामी कृष्ण। अथेदानीं पूर्वोक्तमेव शक्तिस्वरूपं निष्कलं सृष्टिम् अनुरुध्य सकलत्वं भजदपि न स्वस्वरूपात् प्रच्यवत इति स्पष्टीकुर्वन् आह। तो एवं सृष्टिक्रमं आराध्य किं भवति अस्य फलं किमपि फलं स्यात् तो तत्र लिखितं ददति परमाहलादलहरीं ददधानः निदधानः सकृदपि स्वात्मानं एवं यदि जानाति प्रत्यभिजानाति पुनः तस्य न स भूयो विजायते पुनरिह तत्समेत्य न पतन्ति कृतान्तमुखे तो अस्य फलं न स्वस्वरूपात् प्रच्यवः स्वस्वरूपात् प्रच्यवः भवति क्व समनीदशायां सहस्र असंख्य पाशजाली निबद्धः जीवः उच्चावचेषु दन्द्रम्यमाणः तिष्ठति सकृदपि पाशच्छेदे सति मलप्रहणे सति उन्मनी अवस्थायां सम्प्राप्तः अत्र उन्मनी तडिल्लेखाकारा या स्वसंविदाकारतया वसति सा वस्तुतः उन्मनी अवस्था एव तो तां सकृदपि प्राप्य पुनः ततः प्रच्यवः न भवति तो तर्हि किं उन्मनी अवस्थायां प्राप्तः पुनः समन्यादि दशां समनी और व्यापिनी शक्ति इत्यादि दशासु नावतरति अवतीर्णः सन्नपि सा यथावत् तिष्ठति एषु पुनः तस्य पाशेन बन्धनं न भवति इति आगमसिद्धान्तम् स्वच्छन्दतन्त्रादौ अस्य बहु विस्तरः वर्तते अधीतं च अस्माभिः सृष्टिक्रमम् अनुरुध्य सकलत्वं भजदपि न स्वरूपात् प्रच्यवता इति अग्रिमे श्लोके स्पष्टीक्रियते अम्ब तत्र कलना पृथक् क्रिया सृष्टितः स्वपथगे क्रमे जया तद्विरूपममलं तनुक्रमो क्रम उद्योग एवमिच्छेद क्रमोद्योगमुख्यचतुरुर्मिसिञ्चितम् योगमुख्यचतुर्विसञ्चितम् तनुक्रम उद्योग मुख्यः उद्योगः यस्य तनुक्रमः किं क्रमः शरीरम् अस्येति तनुक्रमः तस्य मुख्यं किम् उद्योगः द्वितीयम् अवभासः तृतीयः चर्वणं चतुर्थम् अलङ्ग्रासः तो विरूपममलं तनुक्रमः अस्य क्रमशरीरम् अस्य यस्य उद्योग इति प्रथमं मुख्यं तो चतुर्भिः ऊर्मिभिः तत् स्वरूपं पुरा यत् स्वरूपे अवस्थिताः तत्स्वरूपं विमलं भवति तत्र तनुक्रमः उद्योगमुख्यभिः सिञ्चितम् अर्थात् एभ्यः चतुरूर्मि सिञ्चितम् ऊर्मयः भवन्ति रश्मयः ऊर्मयः शक्तयः अपि भवन्ति चतुर्भिः सिञ्चितम् अभिषिक्तम्
त्रिशिषु चतुर्थः तैलवत् आसेच्य। अम्ब तत्र कलना हे अम्ब तत्र पृथक्क्रिया कलना सृष्टिता स्वपदगे क्रमे च सृष्टि स्थिति लय तिरुधा अनुग्रह इत्यादि स्वपथे क्रमे च यत् तव विमलं स्वरूपं योगिभिः स्वात्माभेदेन अभ्युपगम्यते तत् किं भवति तनुक्रमः उद्योगमुख्य चतुरूर्मिभिः अभिषिच्यते अर्थात ततः प्रत्यवः न भवति प्रच्युतः सन्नपि सुमहिमातः तस्य प्रत्यवः न भवति यथा परमेश्वरः निशाटने निशाचर्यायां यथा राजभटाः स्व राजपुरुषत्वं संगोप्य साधारण चौर इत्यादि भटादिरूपं धार्य स्वराज्ये स्वरूपं तिरोधाय साधारणवेषेण राज्ये पर्यटन्ति स्म एवमेव परमेश्वरः स्वयं मायाधस्तनीयेषु पशुरूपम् आसाद्य सा अधस्तनीयेषु भुवनेषु चरति किन्तु तस्य किं भवति स्वरूपहानिः न भवति तस्य स्वरूपात् प्रत्यवः न भवति स कदानीं शैलूषवेषं धृत्वापि साधारण भटवेषं विधृत्यापि तस्य किं न भवति स्वरूपात् प्रत्ययः न भवति स तु राजा एव भवति एवमेव परमेश्वरः अधस्तनीयासु भूमिकासु कञ्चुकितः सन् पाशबद्धः सन्नपि तस्य परमेश्वरत्वं न भ्येति तथापि तत्त्वत् पञ्चकृत्यानि करोति सा यत्र मालिनी विजयोत्तरस्य तत्र उदाहरणं दीयते अस्य विचारः श्वः भविष्यति ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानंद रूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्म परमार्थावभास Swami